नमस्कार मित्राणि, शुभ संध्या। पूर्वं वयं विगतदिने साङ्ख्यदर्शनविषये चर्चां कृतवन्तः। सामान्यरूपेण अपि ज्ञातवन्तः दर्शनम् इत्युक्ते किं, साङ्ख्यदर्शनं नाम किम् अस्ति, साङ्ख्यदर्शनस्य परिभाषा इत्यादि विषये चर्चां कृतवन्तः एव। अद्य चर्चां कुर्मः योगदर्शनं विषये एव। शिक्षाशास्त्री प्रवेशपरीक्षार्थं ये केऽपि सिद्धतां कुर्वन्ति तेषां कृते तु सत्रमिदम् अत्यन्तं महत्त्वपूर्णं भवति। पुनश्च ये केऽपि दर्शन इत्यादि विषये अध्ययनं कर्तुम् इच्छन्ति तेषां कृते अपि अत्यन्तं महत्त्वपूर्णं भवति एव। पश्यामः योगदर्शनम् इत्युक्ते किं, जानीमः एव सामान्यरूपेण योगस्य इदानीं भारते न केवलम् अपि तु समग्र विश्वे अपि एतस्य महत्त्वम् अस्ति योगस्य। चर्चां कुर्मः योगदर्शनसम्पर्के। पश्यामः योगदर्शने किम् अस्ति, योग अष्टांग योग इत्युक्ते किं, योगदर्शनस्य परिभाषा का अस्ति, पुनश्च परीक्षोपयोगी केचन प्रश्नानां सम्पर्के अपि आलोचनां कुर्मः एव। पश्यन्तु, दर्शनविषये एकवारं पुनश्च पश्यन्तु। दर्शनं द्विविधम् अस्ति, एकमस्ति आस्तिकम्, अन्यम् एकं भवति नास्तिकम्। आस्तिकदर्शनानां सम्पर्के यदि चर्चां कुर्मः चेत् आस्तिकदर्शनानि षड् सन्ति। तेषु वर्तन्ते साङ्ख्य, अनन्तरं योगः। योगदर्शनविषये तु अद्य चर्चां कुर्मः एव वयं। तथैव अन्ये ये दर्शनानि सन्ति, न्यायदर्शनं भवतु, वैशेषिकदर्शनं भवतु, पुनश्च मीमांसां भवतु, वेदान्तदर्शनम्, एवं प्रकारेण आस्तिकदर्शनानां सम्पर्के यदि आलोचनां कुर्मः चेत् षड् आस्तिकदर्शनानि सन्ति एव। तथैव नास्तिकदर्शनानां सम्पर्के अपि बहूनां मतं भवति। एतत् नास्तिकदर्शनम् अपि षड्भागेषु विभक्ता इति। किन्तु मुख्यरूपेण पश्यामः चेत् नास्तिकदर्शनम् अपि त्रिषु भागेषु विभक्ता भवन्ति। एकं भवति चार्वाकदर्शनं, बौद्धदर्शनं, जैनदर्शनं। एवं प्रकारेण अपि नास्तिकदर्शनं त्रिषु भागेषु विभक्तं भवति। परवर्ती समये बौद्धदर्शनस्य अपि विविधाः विभक्ताः भवन्ति एव। तर्हि मित्राणि, गतदिने वयं चर्चां कृतवन्तः आस्तिकदर्शनस्य साङ्ख्यदर्शनसम्पर्के। अद्य चर्चां कुर्मः योगदर्शनसम्पर्के। योगं नाम, योगदर्शनम् इत्युक्ते किं, योगम् इत्युक्ते किम्, एतस्य प्रवर्तकः कः आसीत्, एतेषु विषयेषु चर्चां भविष्यति एव। योगदर्शनस्य प्रवर्तकः यदि पश्यामः तर्हि एतस्य योगदर्शनस्य प्रवर्तकः भवति महर्षि पतञ्जलि एव। महर्षि पतञ्जलिना एव योगदर्शनस्य प्रवर्तकः भवति। साम्प्रतिकसमये यदि लघुबालान् भवन्तः पृच्छन्ति योगः इत्युक्ते के, नाम योगस्य प्रवर्तकः कः इति पृच्छति चेत् कश्चन वक्तुम् अर्हति एव, रामदेव इति। किन्तु प्रकृतपक्षे योगदर्शनस्य प्रवर्तकः कः भवति, नाम महर्षि पतञ्जलि एव। पश्यन्तु, योगदर्शनस्य जनकः भवति महर्षि पतञ्जलि। बहूनाम् अपि अत्र द्विधा भवति, समस्या भवति, द्वन्द्वः भवति। यद् व्याकरण महाभाष्यकारस्य रचनाकार पतञ्जलि पुनश्च योगदर्शनस्य रचनाकार पतञ्जलि, एतयोः मध्ये कः प्रभेदः वा? बहूनां मतं भिन्नं भिन्नम् अस्ति। केचन वदन्ति न पतञ्जलि उभयम् एकः इति, केचन वदन्ति नै पतञ्जलि द्वयमपि भिन्नं भिन्नम् इति। अनेक नाम जनानां मतम् एवमपि भवति यत् पतञ्जलि काचित् एका उपाधि अस्ति, यथा शङ्कराचार्य तथैव एका काचित् उपाधि भवति। यदनुगुणम् एव तस्य महाभाष्य रचनाकार पतञ्जलिः भिन्न, पुनश्च योगदर्शनकार पतञ्जलि भिन्न इत्यपि तेषां मतं भवति। परित्यजन्तु एव, केवलम् इदानीं स्मरणे स्थापयन्तु। योगदर्शनस्य प्रवर्तकः कः भवति, महर्षि पतञ्जलि। अत्र त्रीणि प्रमाणानि सन्ति। योगदर्शने कति प्रमाणानि भवन्ति, त्रीणि प्रमाणानि सन्ति। नैके नाम बहुवारं परीक्षासु अपि आगच्छति एव। योगदर्शने कति प्रमाणानि सन्ति इत्युक्ते त्रीणि प्रमाणानि सन्ति। प्रारम्भिकसमये प्रत्यक्षम्, अनुमानम्, आगमः, एवं प्रकारेण त्रीणि प्रमाणानि सन्ति। प्रत्यक्षम् इत्युक्ते यत् भवति, यद् वयं चक्षुद्वारा पश्यामः तदेव भवति प्रत्यक्षम्। अहम् इदानीं कक्षा चालयामि इत्युक्ते दर्शनविषये वयं चर्चां कुर्मः। भवन्तः प्रत्यक्षरूपेण पश्यन्ति प्रत्येकं वाक्यम्, एतद् भवति प्रत्यक्षम्। यथा IPL अस्ति, भवन्तः स्टाडियं प्रति गत्वा पश्यन्ति, एतद् भवति प्रत्यक्षम्। अवगच्छन्ति खलु? प्रत्यक्षम् इत्युक्ते चक्षुः पुरतः यद् भवति तदेव उच्यते प्रत्यक्षम् इति। अनन्तरमस्ति अनुमानम्। अनुमानं कृत्वा वदामः वयं, यथा कुत्रचित् कोलाहलं नाम अथवा दूरे नाम मैक् तः वयं शृणुमः चौका छक्का इत्यादि विषये, अनन्तरं वयं वक्तुं शक्नुमः तत्र क्रीडास्पर्धा चलति इति। अन्यथा तत्र यदि गीतादिकं वयं शृणुमः तत्र वक्तुं शक्नुमः तत्र नाटक इत्यादिकमपि चलति इति, रङ्गारङ्गकार्यक्रमः चलति इति। अतः एतद् भवति अनुमानम् इति। अनन्तरम् अस्ति आगमः। पातञ्जलियोगसूत्राणां भाष्यकारः भवति व्यासः।
पातञ्जल योगसूत्र एतदपि किञ्चित् अवगच्छन्तु यतोहि एतस्य रचनाकारः भवति पतञ्जलि अतः च तस्य नाम्ना एव एतस्यापि काचित् अन्य एक नाम भवति पातञ्जल योगसूत्रम् इति। पतञ्जलि योगसूत्रं नास्ति, पातञ्जल योगसूत्रम् इति भवति। पातञ्जल योगसूत्रस्य भाष्यकारकः भवति व्यासः इति। योगदर्शने यदि पश्यामः चेत् चत्वारः पादाः सन्ति एव, यथा समाधिपादः, साधनपादः, विभूतिपादः, कैवल्यपादः। बौद्धदर्शने अपि एतेषु एव केचन बिन्दवः अपि गृहीताः सन्ति। नाम नास्तिकविषये तु जानन्ति एव, नास्तिकाः वेदनिन्दुकाः भवन्ति, ते वेदेषु न विश्वासं कुर्वन्ति। किन्तु बौद्धदर्शनं यदि वयं पश्यामः, बौद्धदर्शने ये केऽपि मतः सन्ति, या कः अपि मतः सन्ति, तासां मतानां संग्रहः अधिकाधिकः आस्तिकदर्शनेषु भवति। यथा बौद्धदर्शने समाधीनां विषये उल्लिखितः अस्ति, तद् योगदर्शनतः एव गृहीताः सन्ति एव। अस्तु, योगदर्शने पादानां संख्या का भवति? चत्वारः भवति। ते च भवन्ति समाधिपादः, साधनापादः, विभूतिपादः, कैवल्यपादः इति। एकवारं पुनश्च श्रावयामि। योगदर्शनस्य प्रवर्तकः कः अस्ति? महर्षि पतञ्जलिः भवति। अत्र प्रमाणानां संख्या यदि पश्यामः चेत् अत्र त्रीणि प्रमाणानि सन्ति: प्रत्यक्षम्, अनुमानं, पुनश्च आगमः। पातञ्जलि योगसूत्राणां भाष्यकार यदि कः अस्ति इति पृच्छति चेत् वक्तुं शक्नुमः व्यासः इति। योगदर्शने चत्वारः पादाः सन्ति। एकमस्ति समाधिपादः, साधनपादः, विभूतिपादः, कैवल्यपादः। एवं प्रकारेण चतुर्षु भागेषु विभक्ताः सन्ति एव। परवर्तिवेदं पश्यामः। योगदर्शनस्य नाम प्रवर्तकः भवन्ति कः? नाम महर्षि पतञ्जलि। किन्तु एतस्य आदिप्रवक्ता कः भवति? हिरण्यगर्भः। इतः पूर्वम् इत्युक्ते पतञ्जलितः पूर्वमेव हिरण्यगर्भः योगदर्शनविषये पूर्वमेव उल्लिखितवान्। किन्तु तस्य सूत्ररूपेण सम्यक् रूपेण उपस्थापन इत्यादिकं पतञ्जलिना कृतमेव। योगदर्शनस्य आदिप्रवक्ता कः अस्ति? हिरण्यगर्भः भवति। एतावत् पर्यन्तं योगदर्शनविषये वयं चर्चां कृतवन्तः। एतस्य प्रवर्तकः कः अस्ति, अत्र कति पादाः सन्ति इत्यादि विषये चर्चा जाता। इदानीं पश्यन्तु, योगः नाम किम्? योगः इत्युक्ते किम्? योगः नाम चित्तबुद्धिनिरोधः। योगः इत्युक्ते चित्तबुद्धिनिरोधः भवति योगः। चित्तं न किम्? चित्तम् इत्युक्ते मनः इति अस्ति। अस्माकं मनःतः ये निवृत्तयः सन्ति, दुःखानि सन्ति, तेषां निवारणं केन भवितुम् अर्हति? नाम योगेन भवितुम् अर्हति। मनः सम्यक् भवति चेत् शरीरसुस्थं भवति। योगः नाम किं? चित्तबुद्धिनिरोधः इति। चित्तं त्रिप्रकारकम्। चित्तमस्ति, अस्माकं मनः अस्ति, त्रिप्रकारकं भवति: प्रख्याशीलं, प्रवृत्तिशीलं, स्थितिलं। चित्तस्य अपि चित्तं त्रिप्रकारकं भवति। एकं भवति प्रख्याशीलं, प्रवृत्तिशीलं, पुनश्च शिथिलम् इति। चित्तस्य पञ्चभूमयः सन्ति। एकमस्ति क्षिप्तं, मूढं, विक्षिप्तं, एकाग्रं, निरुद्धम्। एते केचन अत्यन्तं महत्त्वपूर्ण अंशाः सन्ति एव। एतेषां विषये किञ्चित् स्मरणे स्थापयन्तु एव। चित्तं कति प्रकारकं भवति? त्रिप्रकारकं भवन्ति: प्रख्याशीलं, प्रवृत्तिशीलं, शिथिलम् इति। तथैव चित्तस्य पञ्चभूमयः भवन्ति। एकं भवति क्षिप्तं, मूढं, विक्षिप्तं, एकाग्रं, निरुद्धम्। एवं प्रकारेण पञ्चभागेषु अपि एते विभक्ताः भवन्ति एव। चित्तस्य पञ्चवृत्तयः सन्ति। चित्तम् इत्युक्ते मनः इति अवगच्छन्तु एव। चित्तस्य पञ्चवृत्तयः सन्ति। एकमस्ति प्रमाणं, विपर्ज्यं, विकल्पः, निद्रा, स्मृतिः। एवं प्रकारेण पञ्चवृत्तयः सन्ति। चित्तस्य विषये पश्यामः चेत् पञ्चक्लेशः: अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशः। एवं प्रकारेण चित्तः अपि पञ्चक्लेशेषु विभक्ताः भवन्ति एव। एकवारं पुनश्च बोधयामि, श्रावयामि, किञ्चित् स्मरणे स्थापयन्तु। योगस्य आदिप्रवक्ता कः अस्ति? हिरण्यगर्भः भवति आदिप्रवक्ता। अनन्तरम् एव योगदर्शने एव पतञ्जलि एतेषां सङ्ग्रहं कृत्वा स्थापयति। अन्यथा योगदर्शनस्य आदिप्रवक्ता भवति हिरण्यगर्भः। योग नाम किं? चित्तबुद्धिनिरोधः इति। योग इति शब्दस्य अर्थं किं भवति? चित्तबुद्धिनिरोधः इति। अनन्तरं पश्यन्तु, चित्तं कति प्रकारकं भवति? त्रिप्रकारकम् अस्ति। एकम् अस्ति प्रख्याशीलं, प्रवृत्तिशीलं, शिथिलम् इति। पुनश्च अस्ति चित्तस्य पञ्चभूमयः। कति भूमयः सन्ति? पञ्चभूमयः। एकमस्ति क्षिप्तं, मूढं, विक्षिप्तं, एकाग्रं, निरुद्धम् इति। अनन्तरमस्ति चित्तस्य पञ्चवृत्तयः सन्ति। कति वृत्तयः? पञ्चवृत्तयः। केचते प्रमाणं, विपर्जयः, विकल्पः, निद्रा, स्मृतिः। चित्तस्य पञ्चक्लेशाः भवन्ति: अविद्या, अस्मिता, राग, द्वेष, अभिनिवेश।
नाम अनेन एव किं भवति, एते सर्वे साक्षात् एव योगदर्शनेन सह सम्पर्किताः भवन्ति एव। योगश्च अष्टाङ्गानां नामानि। अष्टाङ्गयोगः इति वदामः खलु, अतः अष्ट अङ्गानां विषयेपि ज्ञानं भवेत् सामान्यरूपेण। अष्टाङ्गानि के च यमः, नियमः, आसनः, प्राणायामः, प्रत्याहारः, धारणा, ध्यानं, समाधि। एवं प्रकारेण योगदर्शने अष्ट अङ्गानि सन्ति। एकवारं पुनश्च पश्यन्तु, यमः, नियमः, आसनः, प्राणायामः, प्रत्याहारः, धारणा, ध्यानं, समाधि। एवं प्रकारेण योगदर्शने अष्ट साधनानि सन्ति, अष्ट अङ्गानि सन्ति एव। पञ्च यमः के सन्ति एकवारम् अवगच्छन्तु। यमः के भवति? अहिंसा, सत्यम्, अस्तेयं, ब्रह्मचर्यम्, अपरिग्रहः। एते पञ्च यमः भवन्ति। योगदर्शने षड्विंशति तत्त्वानि सन्ति। कति तत्त्वानि सन्ति? षड्विंशति। साङ्ख्यदर्शने 25 आसन्, अत्र षड्विंशति सन्ति। प्रायः समान एव। तत्र ये सन्ति अत्रापि ते एव वर्तन्ते, केवलम् अत्र ईश्वरः इति एकं नाम अतिरिक्तम् अस्ति। तथापि पश्यन्तु, षड्विंशति तत्त्वानि के च ते? प्रकृतिः, महत्त्वम्, अहङ्कारः, पुरुषः। एते पञ्च अभवन् एव। मनः, इतोपि मनः, एते पञ्च अभवन् एव। पुनश्च पञ्च ज्ञानेन्द्रियाणि, पञ्च कर्मेन्द्रियाणि, पञ्च महाभूतानि, पञ्च तन्मात्राणि। रूप रस गन्ध एते तन्मात्राणि भवन्ति। पुनश्च ईश्वरः। एते सर्वान् आहत्य संख्या भवति षड्विंशति। एते षड्विंशतीनां विषये अत्र अधिकाधिकः वर्णनं भवति एव। पुनश्च एकवारं पश्यन्तु, के च ते षड्विंशति। प्रारम्भिकसमये भवति प्रकृतिः, महत्त्वम्, अहङ्कारः, पुरुषः, मनः तु विस्मरामि एव, मनः। पुनश्च भवति पञ्च ज्ञानेन्द्रियाणि, पञ्च कर्मेन्द्रियाणि, पञ्च महाभूतानि, पञ्च तन्मात्राणि। पुनश्च ईश्वरः। पञ्च तन्मात्राणि नाम रूप रसः गन्धः, एते भवन्ति पञ्च तन्मात्राणि एव। योगदर्शने पञ्च प्राणाः सन्ति। योगदर्शने कति प्राणाः भवन्ति? पञ्च प्राणाः। एकमस्ति प्राण, अपान, उदान, व्यान, शमान। एवं प्रकारेण पञ्च प्राणाः सन्ति एव। कति सिद्धयः सन्ति? अष्टसिद्धयः। अणिमा, लघिमा, महिमा, प्राप्ति, प्रकाम्य, ईश्वत्वं, वसित्वं, पुनश्च गरिमा। एवं प्रकारेण अष्टसिद्धयः अपि सन्ति। एतेषां विषये संख्याविषये किञ्चित् ध्यानं स्थापनीयं, यतोहि संख्यात्मकदृष्ट्या एव प्रश्नः आगच्छति एव। कस्मिन् अष्टाङ्गयोगे के सन्ति, अत्र कति तत्त्वानि सन्ति, कति सिद्धयः सन्ति, एतादृशः प्रश्नः बहुवारं भवति। अतः एतेषु विषयेषु किञ्चित् ध्यानम् अस्माकं दातव्यमेव। पुनश्च वदामि, योग अष्टाङ्गानि भवन्ति। यमः, नियमः, आसनः, प्राणायामः, प्रत्याहारः, धारणा, ध्यानं, समाधि। पञ्च यमः सन्ति। अहिंसा, सत्यम्, अस्तेयं, ब्रह्मचर्यम्, अपरिग्रहः। एतेषां स्क्रीन्शाट् अपि नेतुम् अर्हन्ति, PDF अपि भवन्तः टेलिग्राम् तः प्राप्तुम् अर्हन्ति एव। योगदर्शने षड्विंशति तत्त्वानि सन्ति। प्रकृति, महत्त्वम्, अहङ्कारः, मनः, पुरुषः, पञ्च ज्ञानेन्द्रियाणि, पञ्च कर्मेन्द्रियाणि, पञ्च महाभूतानि, पञ्च तन्मात्राणि, ईश्वरः। एतान् आहत्य संख्या भवति षड्विंशति एव। परवर्ती समये अस्ति योग पञ्च प्राणाः सन्ति। प्राणः, अपानः, उदानः, व्यानः, समानः। एवं प्रकारेण पञ्च प्राणाः अपि भवन्ति। अष्टसिद्धयः सन्ति। अणिमा, लघिमा, महिमा, प्राप्ति, प्राकाम्य, ईशित्वं, वसित्वं, गरिमा। एवं प्रकारेण अष्टसिद्धयः अपि भवन्ति एव। सम्प्रति तु सामान्यतया वयं योगदर्शनसम्पर्के चर्चां कृतवन्तः। इदानीम् एतस्य विषये योगदर्शनसम्पर्के केऽपि प्रश्नाः सन्ति। प्रश्नानाम् आलोचनं कुर्मः एव। प्रथमप्रश्नः अस्ति, योगदर्शनस्य आदिमवक्ता कः? आदिमवक्ता इत्युक्ते आदिमप्रवक्ता इति भवति, आदिमरचनाकारः। एवं प्रकारेण वक्तुं शक्नुमः एव। हिरण्यगर्भः, कपिलः, व्यासः, नारदः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। योगदर्शनस्य आदिमवक्ता कः इति अत्र सम्यक् उत्तरं भवति हिरण्यगर्भः इति। योगदर्शनस्य आदिमप्रवक्ता अथवा प्रवक्ता यः कोऽपि भवति, भिन्नभिन्नरूपेण शब्दानां चयनं तत्र केवलं भवति। योगदर्शनस्य आदिमवक्ता भवति हिरण्यगर्भः इति। कपिलः कस्य भवति? महर्षि कपिलः भवति। उपनिषत् कालिका कविः अस्ति। महर्षि कपिलः भवति सांख्यदर्शनस्य एव। परवर्ती समये सांख्यकारिका ईश्वरकृष्णद्वारा विरचितम् आगच्छति, अतः अयं विकल्पः न भवति एव। व्यासः भाष्यकारः भवति। पतञ्जलिना विरचितं
योगदर्शनस्य भाष्यकारः भवति व्यासः एव, अतः अयं विकल्पः न भवति। कदाचित् प्रश्नः आगच्छति ये चेत् योगदर्शनस्य भाष्यकारः कः अस्ति चेत् तत्र भवन्तः व्यास इति लिखितुं पारयन्ति, नारदः अपि न भवति। अतः सम्यक् विकल्पः भवति हिरण्यगर्भः, योगदर्शनस्य आदिमवक्ता भवति हिरण्यगर्भः इति। परवर्ती प्रश्नं प्रति गच्छन्तु। योगदर्शनस्य सूत्रकारः कः अस्ति? योगदर्शनस्य सूत्रकारः कः अस्ति? आदिमवक्ता इत्युक्ते यः प्रथमे लिखितवान्। कः लिखितवान् प्रथमे? हिरण्यगर्भः एव। परवर्ती प्रश्नः अस्ति योगदर्शनस्य सूत्रकारः कः अस्ति? सूत्रेण तेषां रचना पुनश्च स्थापनं सम्यक् रूपेण उपस्थापनम् इत्यादि सर्वं कार्यं कः करोति? योगदर्शनस्य सूत्रकारः कः? बादरायणः, पतञ्जलि, कणादः, अक्षपादगौतमः। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं किं भवति? योगदर्शनस्य सूत्रकारः कः इति सम्यक् विकल्पं पश्यामः चेत् अत्र भवति, भवन्तः सर्वेपि जानन्ति, महर्षि पतञ्जलि एव योगदर्शनस्य सूत्रकारः भवति इति। एतत् ज्ञातवन्तः यद् भवन्तः पतञ्जलि योगदर्शनस्य सूत्रकारः। अन्येषां विषये अपि सामान्यरूपेण पश्यन्तु। कणादः, कणादः कस्य दर्शनस्य भवति? तथैव कणादः भवति वैषयिकदर्शनस्य एव प्रवक्ता। पुनश्च अक्षरपादगौतमः इत्युक्ते गौतम ऋषि न्यायदर्शनस्य एव प्रवक्ता। इत्युक्ते कणादः भवति वैषयिक, अक्षरपादगौतमः भवति न्यायदर्शनं। तथैव बादरायणः भवति एव वेदान्तदर्शनस्य एव प्रवक्ता। अत्र भवन्तः चतुर्णां दार्शनिकानां विषये भवन्तः ज्ञातुं पारयन्ति। प्रारम्भिकसमये बादरायणः भवति वेदान्तदर्शनस्य, पतञ्जलि भवति योगदर्शनस्य, कणादः भवति वैषयिकदर्शनस्य, अक्षरपादगौतमः भवति न्यायदर्शनस्य। एवं प्रकारेण भवन्तः इतः चतुर्णां दार्शनिकानां विषये अपि ज्ञातुं पारयन्ति एव। सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः। पुनश्च किञ्चित् बोधयामि। बादरायणः भवति वेदान्तदर्शनं, योगदर्शनं पतञ्जलि, महर्षि कणाद वैषयिक, अक्षरपादगौतम न्यायदर्शनं। परवर्ती प्रश्नः अस्ति चित्तबुद्धिनिरोधः इत्युक्ते कः भवति? चित्तबुद्धिनिरोधः इत्युक्ते कः भवति? तितिक्षा, भोगः, अहङ्कारः, योगः। एवं प्रकारेण चत्वारः विकल्पाः सन्ति। तितिक्षा, भोगः, योगः, अहङ्कारः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। चित्तबुद्धिनिरोधः इत्युक्ते कः? सम्यक् उत्तरं भवति योगः नाम चित्तबुद्धिनिरोधः इति। सम्यक् उत्तरं भवति योगः इत्युक्ते चित्तबुद्धिनिरोधः इति। सम्यक् विकल्पः भवति तृतीयविकल्पः योगः इति। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः भवति योगमतेन कति तत्त्वानि सन्ति? योगदर्शनानुसारं कति तत्त्वानि सन्ति एव? 15, 18, 25, 26। समीचीनम् उत्तरं च जानन्ति वक्तुम् अर्हन्ति एव। योगदर्शनानुसारं कति तत्त्वानि सन्ति? 15, 18, 25, 26। पश्यामः चेत् अत्र समीचीनं विकल्पः भवति एव 26 इति। योगदर्शनानुगुणं कति प्रमाणानि सन्ति? क्षणमेकं। योगदर्शनानुगुणं 26 तत्त्वानि सन्ति। ये खलु तत्र साङ्ख्यदर्शने आसन् ते तु सन्ति एव। पुनश्च तेषाम् अनन्तरं भवति ईश्वरः इति। इत्युक्ते प्रारम्भिकसमये प्रकृति, पुरुषः, महत्त्वम्, अहङ्कारः, मनः, पञ्च ज्ञानेन्द्रियाणि, पञ्च कर्मेन्द्रियाणि, पञ्च महाभूतानि, पञ्च तन्मात्राणि, पुनश्च ईश्वरः। 26 तत्त्वं भवति ईश्वरः। एते सर्वे एव तत्र योगदर्शने सन्ति एव। सम्यक् विकल्पः भवति अत्र 26 इति। योगमतेन कति तत्त्वानि सन्ति? 26 तत्त्वानि सन्ति। एकवारं पुनश्च वदामि। प्रकृतिः, पुरुषः, अहङ्कारः, पुनश्च महत्त्वं, मनः, एते पञ्च। पुनश्च तत्र अनन्तरम् आगच्छति एव पञ्च ज्ञानेन्द्रियाणि, पञ्च कर्मेन्द्रियाणि, पञ्च तन्मात्राणि, पञ्च महाभूतानि, पुनश्च ईश्वरः। एवं प्रकारेण 26 तत्त्वानि सन्ति। योग अङ्गानि कति सन्ति? कति योग अङ्गानि सन्ति? 5, 6, 7, 8। अत्यन्तसरलः प्रश्नः अस्ति। कति योग अङ्गानि सन्ति? सम्यक् विकल्पं यदि पश्यामः तर्हि अत्र सम्यक् विकल्पः भवति कति योग अङ्गानि सन्ति? 8 योग अङ्गानि सन्ति। सम्यक् विकल्पः अत्र भवति 8 योग अङ्गानि सन्ति इति। परवर्ती प्रश्नं प्रति गच्छामः। सम्यक् विकल्पः तु ज्ञातवन्तः एव। कति योग अङ्गानि सन्ति? 8 योग अङ्गानि सन्ति एव। परवर्ती प्रश्नः अस्ति योगमतेन कति प्रमाणानि स्वीकृतानि?
योगदर्शनानुगुणं कति प्रमाणानां स्वीकारम् अभवत् एव। त्रीणि पञ्च चत्वारि षट्, त्रीणि चत्वारि पञ्च षट् एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। योगमतेन कति प्रमाणानि स्वीकृतानि, सम्यक् विकल्पं यदि पश्यामः अत्र सम्यक् विकल्पः भवति योगमतेन त्रीणि प्रमाणानि स्वीकृतानि एव। कानि च तानि एकवारं तदपि जानन्तु। प्रत्यक्षं, पुनश्च अस्ति अनुमानं, पुनश्च अस्ति आधारः। एकवारं पुनश्च वदामि, प्रत्यक्षं अनन्तरम् अस्ति अनुमानं पुनश्च आगमः, एवं प्रकारेण योगमतेन त्रीणि प्रमाणानि स्वीकृतानि एव। परवर्ती प्रश्नः अस्ति सप्तमप्रश्नः, योगदर्शने नियमः कति, योगदर्शने कति नियमाः सन्ति इति प्रश्नः अस्ति एव। 8 7 5 षट्, 8 7 5 षट् एवं प्रकारेण चत्वारः विकल्पाः सन्ति। कति नियमाः सन्ति इति प्रश्नं करोति एव। पश्यामः चेत् तत्र समुचितविकल्पः भवति एव। योगदर्शने 5 नियमाः सन्ति। कति नियमाः इत्युक्ते 5 नियमाः सन्ति एव। के च ते नियमाः एकवारं तदपि वयं जानीमः एव। परवर्ती प्रश्नं प्रति गच्छामः। योगमते समाधि कति विधयः, योगदर्शनानुगुणं समाधि कति विधयः, त्रिविधः, द्विविधः, चतुर्विधः, पञ्चविधः। योगदर्शनानुगुणं समाधि कति विधः इति प्रश्नं करोति एव। पश्यामः चेत् तत्र समुचितम् उत्तरं भवति योगदर्शनानुसारं समाधि भवति द्विविधः एव। कति विधः इत्युक्ते समाधि द्विविधः भवति। परवर्ती प्रश्नं पश्यन्तु। योगदर्शने प्रतिपादितः सिद्धयः कति, कति सिद्धयः अस्ति एव। योगदर्शने कति सिद्धयः सन्ति एव। 3 4 पुनश्च अस्ति 5 अन्ते अस्ति एव 8 इति। कति सिद्धयः सन्ति, योगदर्शनानुसारं सिद्धानां संख्या भवति 8 एव। योगदर्शने कति सिद्धयः सन्ति, 8 सिद्धयः सन्ति। के च ते एकवारं तदपि भवन्तः द्रष्टुम् अर्हन्ति। योगदर्शने सिद्धानां संख्या भवति 8। ते च वर्तन्ते, भवन्तः द्रष्टुम् अर्हन्ति अत्र अणिमा, लघिमा, महिमा, प्राप्ति, प्राकाम्य, ईश्वरं, वसित्वं, ईशित्वं, क्षम्यताम्, ईशित्वं, वसित्वं, गरिमा। एवं प्रकारेण योगदर्शने 8 सिद्धयः सन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। दशमप्रश्नः अस्ति। योगदर्शने कति चित्तवृत्तयः सन्ति, योगदर्शने कति वृत्तयः सन्ति, 2 3 5 षट्। पुनश्च एकवारं पश्यन्तु। कति चित्तवृत्तयः सन्ति, 2 3 5 षट्। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव। अत्र 5 चित्तवृत्तयः सन्ति। कति चित्तवृत्तयः सन्ति, 5। चित्तवृत्तयानां संख्या भवति 5 एव। के च ते एकवारं पश्यन्तु एव। 5 चित्तवृत्तयः भवन्ति। एकं भवति प्रमाणं, विपर्ययः, विकल्पः, निद्रा, स्मृति। कति चित्तवृत्तयः सन्ति इत्युक्ते 5 चित्तवृत्तयः सन्ति। ते च भवन्ति प्रमाणं, विपर्ययः, विकल्पः, निद्रा, स्मृति। एवं प्रकारेण 5 चित्तवृत्तयः भवन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। एतत्तु ज्ञातवन्तः एव। कति चित्तवृत्तयः सन्ति, 5 चित्तवृत्तयः सन्ति एव। योगदर्शने ईश्वर अस्ति, पुरुषविशेषः, प्रकृते परिणामः, ब्रह्मरूपः, जगत्कर्ता। प्रश्नमत्र पृच्छति। योगदर्शनानुसारं ईश्वरः कः अस्ति, योगदर्शनानुसारं ईश्वरः अस्ति, पुरुषविशेषः भवति अथवा प्रकृतिपरिणामः भवति, ब्रह्मरूपः अस्ति अथवा जगत्कर्ता। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति योगदर्शनानुसारम् ईश्वरः भवति एव पुरुषविशेषः इति। ईश्वरः कः भवति, पुरुषविशेषः इति। परवर्ती प्रश्नं प्रति गच्छामः। सम्प्रज्ञातसमाधिः कति विधयः, प्रश्नः अस्ति एव। सम्प्रज्ञातसमाधिः कति विधयः इति। 3 4 5 7। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। सम्प्रज्ञातसमाधिः कति विधयः इति। अत्र पश्यामः चेत् अत्र समीचीनं विकल्पं भवति एव। सम्प्रज्ञातसमाधिः भवति चतुर्विधा इति। चतुर्धा भवति एव सम्प्रज्ञातसमाधिः अस्माकं चतुर्धा भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नं किमस्ति एकवारं पश्यन्तु। योगदर्शने 4 पादेषु किं न भवति, यद् योगदर्शनम् अस्ति तत्र 4 पादाः सन्ति किल, तेषु 4 पादेषु किं न भवति, समाधि, साधना, विभूति, प्रमाणम्। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। ये 4 पादाः सन्ति तेषु 4 पादेषु किं न भवति। अत्र पश्यामः चेत् अत्र समीचीनं विकल्पः भवति प्रमाणं।
प्रमाणम् इति चतुर्षु पादेषु न भवति एव। समाधिपादः भवति, साधनपादः भवति, विभूतिपादः इत्यपि भवति, तदुपरन्त कैवल्यपादः इत्यपि भवति एव। नाम चत्वारपादः के च वर्तन्ते? समाधिपादः, साधनपादः, विभूतिपादः, कैवल्यपादः। एवं प्रकारेण चत्वारः पादाः भवन्ति एव, किन्तु प्रमाणम् इति न भवति। परवर्ती प्रश्नं प्रति गच्छामः। 14 प्रश्न किमस्ति एकवारं पश्यामः। योगस्य लक्षणं किम्? योगस्य लक्षणं किम् इति प्रश्नमस्ति एव। कर्मसु कौशलं, युतसिद्धयोः सम्बन्धः, चित्तबुद्धिनिरोधः, सन्निकर्ष विशेषः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। योगस्य लक्षणं किम्? पश्यामः चेत् अत्र समुचितविकल्पः भवति चित्तबुद्धिनिरोधः एव योगस्य लक्षणं भवति एव। किं नाम योग? चित्तबुद्धिनिरोधः एव योगदर्शनस्य एकं लक्ष्यं भवति एव। अत्यन्त सरलः प्रश्नः भवति, नाम एतादृशप्रश्नाः अपि परीक्षासु भवितुमपि अर्हन्ति। योगस्य लक्षणं किं नाम? चित्तबुद्धिनिरोधः एव योगस्य लक्षणं भवति एव। योगमते प्रणवो अस्ति। परवर्ती प्रश्नः अस्ति एव, 15 प्रश्नः अस्ति। योगस्य प्रणवो अस्ति। योगस्य वाचकः, ईश्वरस्य वाचकः, जपस्य वाचकः, वैराग्यस्य वाचकः। योगमते प्रणवो अस्ति। योगस्य वाचकः, ईश्वरस्य वाचकः, जपस्य वाचकः, वैराग्यस्य वाचकः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। योगमते प्रणवो भवति एव श्रेष्ठ। प्रणवो नाम श्रेष्ठ भवति ईश्वरस्य वाचकः एव। ईश्वरस्य वाचकः एव योगमते प्रणवो इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। ईश्वरस्य अस्तित्वे किं प्रमाणम्? ईश्वरस्य अस्तित्वे किं प्रमाणम् अस्ति? अनुमानं, प्रत्यक्षम्, उपमानम्, अनुपलब्धि। 4 विकल्पाः सन्ति एव। ईश्वरस्य अस्तित्वविषये किं प्रमाणं भवति एव? पश्यन्तु, न तु भवन्तः दृष्टवन्तः ईश्वरं, न तु अहं दृष्टवान्। अतः ईश्वरविषये वयं किं कर्तुं शक्नुमः? अनुमानं कर्तुं शक्नुमः एव। अतः समीचीनं विकल्पः भवति एव अनुमानम् इति। यतोहि जानन्ति एव अत्र योगदर्शने 3 प्रमाणानि सन्ति। एकम् अस्ति प्रत्यक्षम्, एकम् अस्ति अनुमानम्, अन्यम् एकम् अस्ति आगमः इति। अतः प्रत्यक्षं तु वयं प्रत्यक्षरूपेण मूर्तिं वयं पश्यामः, न तु ईश्वरं पश्यामः। अतः ईश्वरं भवति अनुमानम् इति योगदर्शनम् अपि स्वीकृतः अस्ति एव। ईश्वरस्य अस्तित्वविषये किं प्रमाणम्? अनुमानम् इति प्रमाणमेव। प्रत्यक्षं न भवति, प्रत्यक्षं तु न दृष्टवन्तः। ये केऽपि दृष्टवन्तः तेषां कृते अपि अत्र अनुमानम् इत्येव ग्रहणीयमेव। परवर्ती प्रश्नं प्रति गच्छामः। योगदर्शने कति क्लेशाः सन्ति? योगदर्शनस्य क्लेशानां संख्या का अस्ति? 2विधः, 6विधः, 5विधः, 3विधः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। योगदर्शनानुसारं क्लेशानां संख्या भवति 3विधः इति। कति विधः क्लेशाः सन्ति? 3विधः क्लेशाः भवन्ति एव। के च ते क्लेशाः एकवारं तदपि सामान्यरूपेण जानीमः एव। क्षम्यताम्, अत्र योगदर्शने क्लेशानां संख्या भवति चेत् 5विधः भवन्ति। 5विधक्लेशाः भवन्ति। के च ते एकवारं पश्यन्तु एव। 5विधक्लेशाः के भवन्ति? अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशः। अविद्या इत्युक्ते ज्ञानं, क्लेश इत्युक्ते कष्टं। योगदर्शनानुसारं भवति कष्ट 5विधः भवति एव। क्लेश इत्युक्ते कष्ट 5विधः भवन्ति। प्रारम्भिकसमये आगच्छति अविद्या, ज्ञानं नास्ति, विद्या नास्ति चेत् तदपि एतादृशम् एकं कष्टं भवति एव। अस्मिता, बुद्धिः नास्ति। रागः, अत्यधिक क्रोधं करोति। द्वेषः, तदपि एतादृशं कष्टं भवति। अभिनिवेशः, एतत् एवं प्रकारेण 5विधक्लेशाः भवन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। 18 प्रश्नः अस्ति। योगदर्शने 26तमं तत्त्वं किम् अस्ति? वयं तु नाम चर्चां कृतवन्तः बहुवारं। कति तत्त्वानि सन्ति इत्युक्ते 26 तत्त्वानि सन्ति। तत्र 26 तत्त्वेषु 26तमं तत्त्वं कः भवति? यमः, नियमः, ईश्वरः, धारणा। अत्यन्त सरलः प्रश्नः। विकल्पाः अपि अत्यन्त सरलाः सन्ति। पश्यामः चेत् तत्र सम्यक् उत्तरं भवति ईश्वरः इति। ईश्वरः एव तत्र 26तमं नाम किं तत्त्वं भवति। नाम पुनश्च एकवारं 26 तत्त्वानां विषये वदामि। अहङ्कारः नाम प्रकृति, पुरुषः, महत्त्वम्, अहङ्कारः, मनः, एते 5 सन्ति। पुनश्च भवन्ति 5 ज्ञानेन्द्रियाणि, 5 कर्मेन्द्रियाणि, 5 महाभूतानि, पुनश्च 5 तन्मात्राणि। अनन्तरमेव 26 भवति ईश्वरः एव। परवर्ती प्रश्नं प्रति गच्छामः। योगमतेन अभिनिवेशः इत्यस्य अर्थः किम्? योगमतेन अभिनिवेशः इत्यस्य अर्थं किम्? समाधि, मरणभयम्, आग्रह, वैराग्यम्। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। योगमतेन अभिनिवेशः इत्यस्य अर्थं किम्?
अत्र योगमतेन अभिनिवेशः इत्यस्य शब्दस्य अर्थं भवति मरणभयम् इति। अभिनिवेशः इत्युक्ते मरणभयम् इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। मोक्षप्राप्त्यै योगदर्शने किम् आवश्यकम् अस्ति इति प्रतिपादितम्। मोक्षप्राप्त्यार्थं योगदर्शने किम् आवश्यकम् अस्ति इति प्रतिपादितम् अस्ति एव। तत्त्वज्ञानं, धर्मः, कर्मकाण्डं, बुद्धिः एवं प्रकारेण चत्वारविकल्पाः सन्ति एव। मोक्षप्राप्त्यै योगदर्शने किम् आवश्यकम् अस्ति इति प्रतिपादितं। सम्यक् विकल्पं भवति एव तत्त्वज्ञानम् इति। मोक्षप्राप्तिनिमित्तं योगदर्शने तत्त्वज्ञानम् एव आवश्यकं भवति एव। मित्राणि, एतदेव आसीत् अद्यतनसत्रं, यत्र वयं चर्चां कृतवन्तः केवलं योगदर्शनसम्पर्के। योगदर्शनस्य सारांशं किञ्चित् नाम दृष्टवन्तः। परीक्षा उपयोगी नाम दृष्ट्या अपि ये केऽपि प्रश्नाः सन्ति तानपि चर्चां कृतवन्तः। पुनः मिलामः नवीनसत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः।